ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಎಲ್ರಿಗೂ ದೀಪಾವಳಿಯ ಹಾರ್ದಿಕ ಶುಭಾಶಯಗಳು. ಕೆಲವರು 5 ದಿನಗಳ ಕಾಲ ದೀಪಾವಳಿಯನ್ನು ಆಚರಿಸುತ್ತಾರೆ ಮತ್ತು ಇನ್ನು ಕೆಲವರು 3 ದಿನಗಳ ಕಾಲ ದೀಪಾವಳಿಯನ್ನು ಆಚರಿಸ್ತಾರೆ. ಆದರೆ ಇವತ್ತಿನ ದಿನ ದೀಪಾವಳಿಯ ಮುಖ್ಯವಾದ ದಿನ. ಯಾಕಂದ್ರೆ ಇವತ್ತು ದೀಪಾವಳಿಯ ಅಮಾವಾಸ್ಯೆ. ಈ ದಿನವು ಅತ್ಯಂತ ಶುಭವಾದದ್ದು ಮತ್ತು ಇವತ್ತು ಗಣೇಶ ಲಕ್ಷ್ಮೀ ದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು. ಅಮಾವಾಸ್ಯೆಯಂದೇ ಯಾಕೆ ಗಣೇಶ ಲಕ್ಷ್ಮೀ ದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು ಅಂತ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳ್ತೇನೆ. ಇವತ್ತು ಈ ಶಕ್ತಿಶಾಲಿ ಗಣೇಶ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ರಾತ್ರಿ ಮಲಗುವ ಮುಂಚೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಇಡೀ ವರ್ಷದ ಫಲ ಒಂದೇ ದಿನದಲ್ಲಿ ಸಿಗುತ್ತದೆ. ಮಹಾಪಾಪ ನಾಶವಾಗುತ್ತದೆ, ಹಣದ ಕೊರತೆಯು ದೂರವಾಗುತ್ತದೆ, ಸಾಲಬಾಧೆ ದೂರವಾಗ್ತದೆ, ಹಣ ಸಂಪಾದನೆಯ ಮಾರ್ಗದಲ್ಲಿ ಬರುವ ಅಡೆತಡೆಗಳು ದೂರವಾಗ್ತವೆ, ಬೇರೆಯವರಿಗೆ ಕೊಟ್ಟ ಹಣ ಹಿಂದಿರುಗಿ ಬರುತ್ತದೆ, ಹಣವನ್ನು ಸರಿಯಾಗಿ ಉಪಯೋಗಿಸುವ ಸದ್ಬುದ್ಧಿ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಗಣೇಶ ಲಕ್ಷ್ಮೀ ದೇವರ ಅಪಾರ ಕೃಪೆ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಇವತ್ತು ಮನೆಯಲ್ಲಿ ಗಣೇಶ ಲಕ್ಷ್ಮೀ ದೇವರಿಗೆ ಗಂಧ, ಅರಶಿನ, ಕುಂಕುಮದ ಬೊಟ್ಟನ್ನು ಇಟ್ಟು ಮಲ್ಲಿಗೆ ಹೂವನ್ನು ಇಡಿ. ಗಣಪತಿ ದೇವರಿಗೆ 21 ಗರಿಕೆ ಹುಲ್ಲನ್ನು ಇಡಿ. ನಂತರ ಎರಡೂ ದೇವರಿಗೂ ತುಪ್ಪದ ದೀಪವನ್ನು ಹಚ್ಚಿ ಅಗರಬತ್ತಿ ಬೆಳಗಿ ಆರತಿಯನ್ನು ಮಾಡಿ. ನೈವೇದ್ಯಕ್ಕೆ ಸಿಹಿ ತಿಂಡಿಯನ್ನು ಅರ್ಪಿಸಿ. ಆರತಿ ಮಾಡಿದ ನಂತರ ದೇವರ ಎದುರಿಗೆ ಮಣೆ ಅಥವಾ ಸ್ವಚ್ಛ ಬಟ್ಟೆಯ ಮೇಲೆ ಕೂತು ದೇವರನ್ನು ನೋಡುತ್ತಾ ಈ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ರಾತ್ರಿ ಮಲಗುವ ಮುಂಚೆಯೂ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ. ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ರಾತ್ರಿ ದೇವರ ಎದುರೇ ಕೂತು ಮಂತ್ರ ಕೇಳಬೇಕೆಂದಿಲ್ಲ. ದೇವರನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಮಂತ್ರ ಕೇಳಿದರೆ ಸಾಕು. ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ತುಂಬಾ ಕಮ್ಮಿ ಸಮಯದಲ್ಲಿ ಫಲ ಸಿಗ್ತದೆ. ಈಗ ದೀಪಾವಳಿಯ ಸಮಯದಲ್ಲಿ ಅಮಾವಾಸ್ಯೆಯ ದಿನವೇ ಗಣೇಶ ಲಕ್ಷ್ಮಿ ಪೂಜೆಯನ್ನು ಯಾಕೆ ಮಾಡುವುದೆಂದರೆ, ಅಮಾವಾಸ್ಯೆಯ ದಿನ ಚಂದ್ರದೇವರು ಕಾಣಿಸುವುದಿಲ್ಲ. ಆದರೆ ಅಮಾವಾಸ್ಯೆಯಿಂದ ಹುಣ್ಣಿಮೆಯವರೆಗೆ ಚಂದ್ರದೇವರ ಗಾತ್ರ ದೊಡ್ಡದಾಗುತ್ತಾ ಹೋಗುತ್ತದೆ. ಅದೇ ರೀತಿ ಅಮಾವಾಸ್ಯೆಯ ದಿನ ಗಣೇಶ ಲಕ್ಷ್ಮೀ ದೇವರ ಪೂಜೆಯನ್ನು ಮಾಡಿದ್ರೆ ಧನ ಸಂಪತ್ತು, ಸುಖ ಸಮೃದ್ಧಿ ಹೆಚ್ಚಾಗ್ತಾ ಹೋಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಯಂ ಬೀಜ ಮಂತ್ರ ಯಾವ ಚಕ್ರಕ್ಕೆ ಸಂಬಂಧಿಸಿದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ, ಅನಾಹತ ಚಕ್ರ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು GN Shetty. GN ಶೆಟ್ಟಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಲಕ್ಷ್ಮೀ ತಾಯಿ ಹಾಗೂ ಪಾರ್ವತಿ ತಾಯಿಯನ್ನು ಬಿಟ್ಟರೆ ಇವರಲ್ಲಿ ಯಾರು ಗಣೇಶ ದೇವರ ತಾಯಿ? ಎ, ಶಾರದೆ ಮಾತೆ, ಬಿ, ಅಹಲ್ಯೆ ಮಾತೆ, ಸಿ, ತಾರೆ ಮಾತೆ, ಡಿ, ಯಶೋದೆ ಮಾತೆ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ದೀಪಾವಳಿ ವಿಶೇಷ ಗಣೇಶ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಗಣೇಶ ಲಕ್ಷ್ಮೀ ದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ದೀಪವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ದೀಪವನ್ನು ಖರೀದಿಸಬಹುದು. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಸೊಸೆ ಕಲಹ, ವ್ಯಾಪಾರ, ವ್ಯವಹಾರ, ಹಣಕಾಸು, ಮದುವೆ, ಸಂತಾನ, ಶತ್ರುಕಾಟ ಇನ್ನು ಮುಂತಾದ ಸಮಸ್ಯೆಗಳಿಗೆ ಬಲಿಷ್ಠ ಪೂಜಾ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಧೃತಾಬ್ಜಯಾಲಿಂಗಿತಮಬ್ಧಿಪುತ್ರ್ಯಾ ಲಕ್ಷ್ಮೀ ಗಣೇಶಂ ಕನಕಭಮಿದೆ. ಓಂ ಶ್ರೀಂ ಗಂ ಸೌಮ್ಯಾಯ ಗಣಪತಯೇ ವರವರದ ಸರ್ವಜನಂ ಮೇ ವಶಮನಾಯ ಸ್ವಾಹಾ. ಧೃತಾಬ್ಜಯಾಲಿಂಗಿತಮಬ್ಧಿಪುತ್ರ್ಯಾ ಲಕ್ಷ್ಮೀ ಗಣೇಶಂ ಕನಕಭಮಿದೆ. ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये। वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये। वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये। वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा। धृताब्जयालिङ्गितमब्धिपुत्र्या लक्ष्मीगणेशं कनकभमिदे। ॐ श्रीं गं सौम्याय गणपतये वरवरद सर्वजनं मे वशमनाय स्वाहा।